58 जातमस्ति। लक्ष्मी कौस्तुभवक्षसं मुररिपुं शंखासि कौमोदकी हस्तं पद्मपलाश ताम्रनयनं पीतांबरं शार्ङ्गिणं मेघश्यामम् उदारपीवरचतुर्बाहुं प्रधानात् परं श्रीवत्साङ्कम् अनाथनाथम् अमृतं वन्दे मुकुन्दं मुदा। तत्र आचार्यः पार्थसारथी मिश्रः शास्त्रदीपिका न्यायरत्नमाला तंत्ररत्नादि बहुग्रंथ प्रणयनेन प्रसिद्धः श्लोकवार्तिकस्य व्याख्याता तस्य अयं शास्त्रदीपिका ग्रंथः भाष्यानुसारेण अधिकरण रचनां करोति। अस्य ग्रंथस्य वैशिष्ट्यं श्लोकवार्तिकस्य व्याख्यान रूपः तर्कपादः अनेन कृतः 400 पद्य परिमितं श्लोकवार्तिकं प्रायः तस्य ग्रंथस्य विवरणं यद्यपि दुष्यकं तथापि अपेक्षितान् अंशान् ग्रंथकारः तर्कपादे योजयति इति विशेषः। अतः शास्त्रदीपिकायाः तर्कपादः सर्वेषां दर्शनानां ज्ञानार्थम् अत्यन्त उपयोगी भवति। तर्कपादम् अपठित्वा दर्शनज्ञानं भविष्यति इति शंकापि न कर्तव्या। अतः शास्त्रदीपिकायाः तर्कपादः तथा उत्कृष्टः भवति इति स्थितिः। तत्र मंगलश्लोकं रचयति लक्ष्मी कौस्तुभ वक्षसं मुररिपुं शंखासि कौमोदकी हस्तं पद्मपलाश ताम्र नयनं पीतांबरं शार्ङ्गिणम् इति भगवतः विष्णोः अत्र नमस्कारात्मकं मंगलं क्रियते। तत्र मीमांसक सिद्धान्ते देवतायाः विग्रहः अस्ति वा न वा? मीमांसक सिद्धान्ते देवतायाः विग्रहादिकं नास्ति इति वार्तिके निरूपितम्। तथापि एते मीमांसकाः आस्तिकाः एव भवन्ति। स्वकीय आचरणे एते देवता विग्रहादिकं स्वीकुर्वन्ति, अन्ये इव ईश्वरास्तित्वं स्वीकुर्वन्ति। वार्तिककारोऽपि विशुद्धज्ञानदेहाय इति आरभ्य नमः सोमार्धधारिणे इति मंगलश्लोकं रचयामास। तस्य श्लोकस्य यज्ञपरतया व्याख्यानं कुर्वन्तोऽपि सन्ति, परन्तु यथाश्रुतार्थः शिव नमस्कार रूपः एव भवति। अत्रापि विष्णु नमस्कार रूपः अयं श्लोकः दृश्यते। लक्ष्मी कौस्तुभ वक्षसं, लक्ष्मीः कौस्तुभ मणिश्च भगवतः वक्षसि वर्तेते। उभौ अपि क्षीराब्धेः जातौ। मुररिपुः सः, मुररिपुः कृष्णावतारे मुरं हतवान्। शंख आसि कौमोदकी हस्तः, सः शंखम् आसिं कौमोदकीञ्च हस्ते गृहीतवान्। पद्मपलाश ताम्रनयनः, अत्र
पद्म पलाश ताम्र नयनः इत्यत्र अर्थवर्णने ईषत् क्लेशः वर्तते। पुण्डरीकं सिताम्भोजम् इति अमरः वर्तते। तत्र पुण्डरीकं सिताम्भोजम् इति भवति चेदपि भगवतः अक्षिणी पुण्डरीक सदृशे इति उच्यते। रक्त पुण्डरीकमपि स्वीक्रियते इति कस्मिंश्चित् अधिकरणे इदं विचारितं नवमाध्याये। अस्माकम् अपेक्षितांशः पद्मपलाश ताम्रनयनं। ताम्रं नयनम् अस्य भवति इत्यर्थः। परन्तु पलाश इत्युक्तं। पलाश शब्दस्य कोऽर्थः? पलाश इति वृक्षविशेषः। तत्र ताम्रत्वं कथम्? तत्र ताम्रत्वं कथम् इति प्रश्नः। अतः एवं वक्तव्यं, पद्मपलाश ताम्र इत्यस्ति किल, पद्मपलाश ताम्रनयनम् इत्यस्य एवम् अर्थवर्णनं कर्तव्यं। पलाशो नाम वृक्षविशेषः, पलाशो नाम पर्णविशेषः। सर्वेपि अर्थाः कोशे वर्तन्ते। पर्णमपि रक्तं भवति वा इति चेत् अत्र पलाशपुष्पं रक्तवर्णं भवति। अत्र पलाशशब्देन पलाशपुष्पं स्वीकर्तव्यं। पलाशकुसुमं भ्रान्त्या इति श्लोकः वर्तते। अतः पलाश एवं पलाशपुष्पं स्वीक्रियताम्, अन्वयः भविष्यति। तथा ताम्रनयनवान् पीताम्बरः। पीतम् अम्बरं यस्य सः पीताम्बर प्रसिद्धं। शार्ङ्गिणम्, अत्र भगवतः सर्वाणि आयुधानि अत्र स्मृतानि। शङ्ख, आसि, कौमोदकी, शार्ङ्गम् इति चत्वारि आयुधानि आगतानि। तत्र अवशिष्टं किम् अस्ति इति चेत् मेघश्यामम् उदारपीवर चतुर्बाहुं प्रधानात् परं श्रीवत्साङ्कम् अनाथनाथम् अमृतं वन्दे मुकुन्दम् इति वर्तते। अत्र प्रधानं भवति चक्रं, तदत्र नोक्तम्। एतेषां सर्वेषां वर्णनात् तदपि अत्र स्मर्यते। भगवतः दिव्य विग्रहः स्मर्यते अनेन। मेघश्यामं, मेघ इव श्यामः मेघश्यामः। उदार पीवर चतुर्बाहुं, उदार नाम दीर्घ, पीवर नाम अत्यन्तं पुष्टियुक्तं, तत्र बृहत् परिमाणं। तादृश चतुर्बाहवः अस्य सन्ति। प्रधानात् परं, प्रधानं नाम प्रकृतिः। तमसः परमो धाता शङ्खचक्र गदाधरः इति स्मरणम् अस्ति, स्मृतिः। तमसः परमो धाता, तमः नाम प्रधानं प्रकृतिः। प्रकृतेः परस्तात् भगवान् तत्र वर्तते। श्रीवत्साङ्कं, श्रीवत्सनामकं चिह्नं तस्य वर्तते। अनाथनाथम् अमृतम्, अमृतं नाम विकाररहितम् इत्यर्थः। वन्दे मुकुन्दं मुदा इति अत्र विशेषः कः इति चेत् कृष्णस्यैव स्तुतिः क्रियते। भगवतः बहवः अवताराः सन्ति। रामस्यापि कर्तुं शक्यते, नृसिंहस्यापि कर्तुं शक्यते। अयं तु ग्रन्थकर्ता कृष्णस्य यादृशो विग्रहः, तादृशविग्रहविशिष्टतया अयं स्तौति इति। अनन्तरश्लोकः। न्यायाभासतमश्चन् शास्त्रतत्त्वार्थदर्शिकां कुमारिलमतेनाहं करिष्ये शास्त्रदीपिकाम्। अयं ग्रन्थः प्राभाकरमत परिशीलनात्मकः ग्रन्थः। अतएव अस्य ग्रन्थस्य विशेषः भाट्टदीपिकादिषु प्राभाकरमतखण्डनं बहु स्वल्पं, बहु अत्यन्तं स्वल्पं।
तत् स्वमतविवरणमेव वर्तते। अत्र तु प्राभाकरमतखण्डनं करोति। अस्य ग्रन्थस्य पूर्वतनः ग्रन्थः प्रकरणपञ्चिका। प्रकरणपञ्चिका खण्डनग्रन्थः अयं च ग्रन्थः उदयनाचार्याणां न्यायकुसुमाञ्जलिग्रन्थात् प्राचीनः। तत्र श्रीभाष्यात् प्राचीनः ग्रन्थः। इदं सर्वं तु तत्र तत्र ग्रन्थेन अस्माभिः लभ्यते। अत्यन्तं प्रामाणिकः ग्रन्थः अयं। न्यायाभासतमः, न्यायाभासः एव तमः। तत्र न्यायाभास इति तत्र विग्रहविषये कश्चन क्लेशः। न्यायानाम् आभासः इति अर्थः नास्ति, तर्हि पूर्वनिपातः भवेत्। न्यायाः इति आभासन्ते न्यायाभासाः। तत्र न्यायत्वेन भासमानाः तेषां वस्तुतः न्यायभिन्नानां तेषां तमस्त्वम् उच्यते। तमसा तमसा शास्त्रं तु छन्नं वर्तते। हेत्वाभासवत् तमसा तावत् शास्त्रं छन्नं वर्तते। न्यायाभास तमश्छन्न शास्त्रं शास्त्रतत्त्वार्थाः छन्नाः भवन्ति। शास्त्रतत्त्वार्थाः न्यायाभास तमसा छन्नाः भवन्ति। तादृशतत्त्वार्थान् दर्शयति इयं शास्त्रदीपिका। कोऽर्थः? प्राभाकराः अपन्यायान् प्रयुज्य जैमिनिसूत्राणां तत्त्वार्थं छादयामासु। अनया दीपिकया अयं प्रदर्शयामि इति वदति। कुमारिलमतेनाहं कुमारिलमतेन इति कथनेन अस्य स्वकपोलकल्पितत्वं निरस्यते। कुमारिलमतेनाहं करिष्ये शास्त्रदीपिकाम् इति तत्र प्रतिज्ञा कृता। इतः परं ग्रन्थः, अयं ग्रन्थः ईषत् कठिनः, प्राचीनपद्धत्या वर्तते वाक्यानि ईषत्, परन्तु अस्माकं क्लेशः नास्ति। ये वेदान्तम् अधीतवन्तः तेषां क्लेशः न भवति। वेदान्तेपि प्राचीनभाषा एवमेव भवति। उदयनाचार्यभाषा वत् न भवति, कठिना न भवति। तात्पर्यटीकादिभाषा वदपि न भवति, सरला भवति, परन्तु प्रमेयबहुला भाषा भवति। पश्यामः। अनेन सूत्रेण नाम अथातो धर्मजिज्ञासा इति प्रथमं सूत्रम्। अत्र न्यायमाला श्लोकाः योजिताः प्रकाशकैः। न्यायमाला तु पार्थसारथिमिश्रग्रन्थात् अर्वाचीनग्रन्थः, परन्तु उभयोः सादृश्यं वर्तते। उभावपि ग्रन्थकारौ भाष्य अनुसारिणौ, खण्डनेववत् स्वतन्त्रौ न। अतः उभयोः परस्परम् उपकार्य उपकारकभावः वर्तते। अतः न्यायमालायाः पठनमपि उपकारकं भवति। वयं तु शास्त्रदीपिकामेव पठामः। अत्र भवन्तः न्यायमालामपि पठन्तु, बहु उपकारकं भवति। न्यायमाला विस्तरः अत्र न योजितः। सर्वथापि सहस्रे द्वे नातिक्रामति संग्रहः इति तत्र वर्तते। माधवाचार्यैः उक्तमस्ति, सर्वथापि सहस्रे द्वे नातिक्रामति संग्रहः। 200 श्लोकेभ्यः अधिकतया मया किमपि अत्र न क्रियते। अतः तत्र भवद्भिः क्षमा कर्तव्या। बहु मया लिख्यते इति न चिन्तनीयम्। न्यायमाला सादृश्यं वस्तुतः न्यायप्रकाशेपि नास्ति। मीमांसा न्यायप्रकाश न्यायमालापेक्षया लघुग्रन्थः, प्रमेयपूर्णः, प्रामाणिकः, प्राचीनग्रन्थः। तथापि न्यायमालायाम् इदं वैशिष्ट्यं वर्तते, अपेक्षितं सर्वं सा लिखति ग्रन्थकारः। तत्र यज्ञायुधानां विषये एवं भवति। अस्तु, अनेन सूत्रेण प्रारिप्सितस्य शास्त्रस्य
श्रोतृ प्रवृत्ति सिद्धये धर्मज्ञानं प्रयोजनं कथ्यते धर्म जिज्ञासा इति वर्तते। धर्माय जिज्ञासा इति विग्रह। अतः वदति श्रोतृ प्रवृत्ति सिद्धये विवेचकाः श्रोतारः प्रेक्षावन्तः श्रोतारः प्रयोजनं विना न प्रवर्तन्ते। आह च वार्तिककारः प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। इदं वाक्यं वार्तिकवचनं। तत्र श्रोतृ प्रवृत्ति सिद्धये धर्मज्ञानं धर्माय जिज्ञासा। तर्हि किं भवति? धर्मज्ञानं भवति इत्यर्थः। धर्मज्ञानं तद् विग्रह प्रदर्शनं वा अर्थकथनं? विग्रह प्रदर्शनं भवति। अश्वायघासः इति एवं तत्र विकारः नास्ति। तथा नास्ति, विकारः नास्ति चेदपि भवति। अश्वायघासः अश्वघासः इति वार्तिकानुसारेण, परन्तु यूपायदारु इत्यादि तत्र आरामगृहम् आरामगृहम् अश्वघासः इत्यादौ अपि प्रकृतिविकृतिभावः नास्ति चेदपि समासः भवति इति तत्र उक्तं वर्तते। पश्यन्तु, श्लोकं पश्यन्तु। अथातो धर्मजिज्ञासा सूत्रमाद्यमिदं कृतं धर्माख्यं विषयं वक्तुं मीमांसाया प्रयोजनम् इति श्लोकः। तत्र यदि समासः चिन्तनीयः तर्हि धर्मस्य जिज्ञासा इत्यपि वक्तुं शक्यते। कृद्योगे षष्ठी भवितुम् अर्हति, परन्तु तथापि वक्तुं शक्यते। परन्तु धर्माय जिज्ञासा इति वार्तिकारेण एव उक्तमस्ति। एवञ्च धर्माय जिज्ञासा नाम धर्मार्थं जिज्ञासा इति नार्थः। यूपाय दारु इत्युच्यते। यूपाय दारु इत्यत्र यूपार्थं साक्षात् दारु नास्ति, यूपोत्पत्त्यर्थं दारु, तद् धर्मज्ञानार्थं भवति इति। यदा हि धर्मजिज्ञासा कर्तव्ये इत्युक्त्वा शास्त्रम् आरभ्यमाणं दृश्यते, तदा नूनमिदं शास्त्रं धर्मज्ञानप्रयोजनमिति अवगम्यते इति। अयम् आशयः। पश्यन्तु, धर्मस्य जिज्ञासा धर्मजिज्ञासा इत्ये विग्रहः भवतु। कृद्योगे षष्ठी भवति, तेन धर्मस्य विषयत्वं लभ्यते, धर्मस्य कर्मत्वं लभ्यते। धर्मस्य कर्मत्वं कथं? विषयत्वरूपकर्मत्वं धर्म विषयक जिज्ञासा इत्यर्थः भवति। परन्तु अथातो धर्म जिज्ञासा धर्म विषयक जिज्ञासां करोमि कर्तव्या, धर्म विषयक जिज्ञासा कर्तव्या इति उक्त्वा शास्त्रस्य आरम्भः क्रियते चेत् तत् अर्थात् ज्ञायते धर्मज्ञानमेव प्रयोजनमिति। धर्मज्ञानमेव प्रयोजनमिति लभ्यते। एवं किल? तद् आर्थिकं वर्तते। धर्म विषयक जिज्ञासा करोमि इत्युक्तौ धर्मज्ञानार्थं करोति इत्यर्थः अगम्यते। अस्तु, तत्र विदितं तावत् प्रयोजनं ज्ञातम्। अस्य शास्त्रस्य प्रयोजनं धर्मज्ञानं। सम्बन्धोऽपि शास्त्रस्य प्रस्तावहेतुर्वक्तव्यः। सम्बन्धोऽपि वक्तव्यः। अधिकारी प्रभृति अनुबन्धचतुष्टयं वर्तते किल? प्रयोजनम्, अधिकारी, सम्बन्धः, विषयः इति अनुबन्धचतुष्टयं वक्तव्यं। विषयस्तु उक्तः एव। धर्मस्य जिज्ञासा इत्युक्तौ धर्मः विषयः इति लब्धम्। अनन्तरं सम्बन्धः वक्तव्यः। शास्त्रस्य प्रस्तावहेतुः सिद्धार्थं सिद्धसम्बन्धं ज्ञातुं ज्ञाता प्रवर्तते, शास्त्रादौ तेन वक्तव्यः सम्बन्धः सप्रयोजनः इति वार्तिककारः। अत्र वार्तिकस्य प्रस्तावं विना तर्कबाधः न चलति। उपरिष्टात् वार्तिकस्य आवश्यकता नास्ति। सिद्धार्थं ज्ञातसम्बन्धं श्रोतुं श्रोता प्रवर्तते, शास्त्रादौ तेन वक्तव्यः सम्बन्धः सप्रयोजनः इति।
पश्यन्तु सम्बन्धस्तु वक्तव्यः सम्बन्धं विना सम्बन्धज्ञानं विना तत्र शिष्यः न प्रवर्तते किमर्थं तद् वदति यथा शास्त्रान्तरेषु शिष्य प्रश्न आनन्तर्यादि सम्बन्धः प्रस्तावकः वर्ण्यते तत्र शास्त्रान्तरेषु इत्युक्तौ वेदान्तशास्त्रे अधि भगवो ब्रह्मेति शिष्यः पृच्छति गुरुः वदति वेदान्त उपदेशं करोति तदा अस्ति किल मुण्डके वाक्यं वर्तते प्रशान्तचित्ताय शमान्विताय येनाक्षरं पुरुषं वेद तत्त्वतो तां ब्रह्म विद्याम् इत्यस्य श्रोत्रियं ब्रह्मनिष्ठं तत्र उपगच्छेत् श्रोत्रियं ब्रह्मनिष्ठं समित्पाणि श्रोत्रियं ब्रह्मनिष्ठम् इति वर्तते किल तत्र तु शिष्यप्रश्न आनन्तर्यं तत्र अर्थशब्दार्थः भवति नापृष्टः कस्यचित् ब्रूयात् इति शास्त्रं न अपृष्टः कस्यचित् ब्रूयात् इति तद्वत् अत्र शास्त्रारम्भे प्रयोजकानां सम्बन्धानाम् अन्यतमो वक्तव्यः अत्र तु कश्चन सम्बन्धः वक्तव्यः प्रयोजकानां गुरोः यद् वचनं तद् वचनं प्रति प्रयोजकः कश्चन सम्बन्धः वक्तव्यः अनेन सम्बन्धेन इदं शास्त्रम् आयातम् अत्र गुरुः कः जैमिनिः तद्विषये वदति अनेन सम्बन्धेन इदं शास्त्रम् आयातम् इति वक्तव्यम् अन्यथा हि असम्बद्ध प्रलपितं स्यात् असम्बद्ध प्रलापित्वे न प्रवर्तेत बुद्धिमान् प्राचीन ग्रन्थः तत्र असम्बद्ध प्रलापित्वे न प्रवर्तेत बुद्धिमान् इति अस्ति तदेव अत्र वाक्येन लिखति अन्यथा हि असम्बद्ध प्रलपितं स्यात् सत्यं सम्बन्धः कश्चन उच्यते सम्बन्धः वक्तव्यः इह तु एवायं प्रयोजनेन शास्त्रस्य साध्य साधनत्व सम्बन्धः स एव शास्त्रस्य प्रस्तावकः नान्यः साध्य साधन भाव सम्बन्धः शास्त्रं हेतुः प्रयोजनं किं धर्मज्ञानं शास्त्रेण धर्मज्ञानं भवति अतः अयं साध्य साधन भावः यः सम्बन्धः वर्तते स एव सम्बन्धः अत्र वक्तव्यः भवति साधनत्वमेव साध्यार्थिनः साधने प्रवृत्तिहेतुः एवं किल इदं यतः साधनं भवति अतः लोकाः प्रवर्तन्ते स्वर्ग साधनं यागः इति जानाति चेत् सः किं करोति यागे प्रवर्तते शास्त्रं धर्मज्ञान साधनम् इति जानाति चेत् शास्त्राध्ययने प्रवर्तते तत्र अस्तु अयं सम्बन्धः कुतः नोक्तः सूत्रकारेण विषयः उक्तः सूत्रकारेण प्रयोजनम् उक्तं सूत्रकारेण तर्हि इदं कुतः नोक्तं सम्बन्धः कुतः नोक्तः इति चेत् प्रयोजनोक्त्यैव अर्थात् ज्ञायते धर्मज्ञानं प्रयोजनं तत्र धर्मः विषयः इत्युक्तौ शास्त्रस्य धर्मज्ञानस्य च सम्बन्धः साध्य साधन भावः इति ज्ञायते एव अत्रेदं चिन्त्यते अत्र इयं चिन्ता क्रियते किम् अध्ययनानन्तरम् इति इदं प्रथमाधिकरणम् इदानीं प्रथमाधिकरणम् आरभ्यते अथातो धर्मजिज्ञासा इति सूत्रस्य विवरणात्मकं प्रथमाधिकरणम् किम् अध्ययनानन्तरं धर्मजिज्ञासया गुरुगृहे अवस्थातव्यम् उत गुरुगृहात् समावर्तितव्यम् अध्ययनं क्रियते अध्ययनं नाम एतेषां मते अर्थज्ञानपर्यन्तम् अध्ययनं सिद्धान्ते वक्ष्यते प्रथमतः अध्ययनम् इति सामान्यतः वदति अध्ययनशब्दार्थः नोक्तः इदानीम् अध्ययनानन्तरं धर्मजिज्ञासया गुरुगृहे अवस्थातव्यम् उत गुरुगृहात् समावर्तितव्यम् गुरुगृहात् समावर्तनं कर्तव्यं किम्
इति वदति। तत्र वदति यदि स्वाध्यायाध्ययन विधिना धर्ममात्रार्थम् अध्ययनं स्वर्गाद्यर्थेन विधीयते ततः तन्मात्रेणैव शास्त्रार्थस्य समाप्तत्वात् अधीत्य स्नायादिति वचनबलेन च समावर्तितव्यम्। तत्र वदति स्वाध्यायोध्येतव्यः इति वाक्यमस्ति। स्वाध्यायोध्येतव्यः इति विधिवाक्यम्। तेन वाक्येन धर्ममात्रार्थम् अध्ययनं कर्तव्यम्। धर्ममात्रार्थम् अध्ययनं नाम अदृष्टार्थम् अध्ययनं कर्तव्यम्। अदृष्टार्थम् अध्ययनं क्रियते चेत् अदृष्टस्य कुत्रचित् पर्यवसानं कर्तव्यं किल। अदृष्टार्थमेव अध्ययनं कर्तव्यं चेत् अदृष्टस्य कुत्रचित् पर्यवसानं कर्तव्यं। तेन अदृष्टेन किं चेत् स्वर्गः फलं स्वर्गाद्यर्थेन इत्युक्तम्। यतः नायं सिद्धान्तः, अतः आदिपदेन यत्किमपि स्वीकर्तुं शक्यते। स्वर्गाद्यर्थे नाम स्वर्गाद्यर्थत्वेन इत्यर्थः। प्राचीनप्रयोगः अर्थेन इति भावप्रधाननिर्देशः स्वर्गाद्यर्थत्वेन विधीयते। ततः तन्मात्रेणैव शास्त्रार्थस्य समाप्तत्वात् तन्मात्रेणैव अस्तु वेदाध्ययनं कृतं, शास्त्रार्थः समाप्तः। शास्त्रं वदति स्वाध्यायोध्येतव्यः इति वदति। शास्त्रार्थः अनुष्ठितः गुरुगृहात् समावर्तितव्यम्। अधीत्य स्नायात् इति स्मृतिवचनबलेन च समावर्तितव्यम्। स्नानम् इति शब्दः वर्तते। स्नानं नाम एतावत्पर्यन्तम् अनेन स्नानं न कृतं वा इति प्रश्नः भवति। ब्रह्मचर्याश्रमे वेदाध्ययनकाले गुरुगृहे स्नानमेव न कृतवान् वा इति चेत् तद् दण्डवद् आप्लवेत् इति गौतमधर्मसूत्रम्। दण्डः तत्र प्राचीनकाले अवगाहनस्नानमेव आसीत्। अतः अवगाहनस्नाने तत्र नद्यां तटागे दण्डः स्थाप्यते चेत् पूर्णतया तस्य मार्जनं न भवति, यथा कथञ्चित् भवति। तद्वदेव स्नानं कर्तव्यं, तस्य क्षालनादिकं न कर्तव्यम् इति आसीत्। अधीत्य स्नायादित्यस्ति किल, तदानीं किं कर्तव्यं, तत्र क्षौरादिकं कृत्वा क्षौरकर्म सर्वं कृत्वा शरीरे वासनाद्रव्याणि, प्राचीनकाले यानि वासनाद्रव्याणि आसन् तैः द्रव्यैः शरीरस्य मलिन अपकर्षणं कृत्वा अनन्तरं गुरुगृहात् बहिर्गत्वा तत्र कोऽपि कन्यां दास्यति वा इति तत्र अटनं कर्तव्यम् इति वर्तते। अधीत्य स्नायादित्यस्य अर्थः स एव इति स्मृतिवचनबलेन च समावर्तितव्यम्। इदानीम् इयं तु चिन्ता। पूर्वपक्षः कः? अथ अक्षरग्रहणादि परम्परा उपजायमान वाक्यार्थ ज्ञानार्थम् अध्ययनं विधीयते। अक्षरराशिग्रहणं वेदाध्ययनं। गुरुः उपदिशति, शिष्यः शृणोति। गुरुः किम् उपदिशति? वेदं शब्दस्वरूपम् उपदिशति इति वयं चिन्तयामः, तावन्मात्रं न। कृष्णपक्षे तथाङ्गानि इत्याद्युक्तरीत्या अङ्गान्यपि गुरुः उपदिशति। तत्र अङ्गान्यपि उपदिशति, एवं वेदाङ्गानि अपि उपदिशति सः। शिक्षा व्याकरणम् इत्यादिकमपि उपदिशति। तर्हि एवम् उपदिशति चेत् यदा वेदाध्ययनं समाप्यते अयं तु सम्यक् व्युत्पन्नः भवति। अङ्गज्ञानम् अस्ति चेत् व्युत्पन्नः एव भवति। तदनन्तरं तस्य कश्चन संशयः भवति। मया तु अङ्गानि अधीतानि, परन्तु बहुषु स्थलेषु संशयः वर्तते। एतदर्थं मया अत्र स्थातव्यं वा न वा इति सः सन्देग्धि। तस्मिन् समये स्थातव्यम् इति सः निश्चिनोति, अन्यथा तु निश्चयः न भवति किल। तर्हि ततस्तस्य विचारमन्तरेण असम्भवात्। अर्थनिश्चयः विचारं विना न भवति।
शर्कराः अक्ताः उपदधाति इति प्रसिद्धं वाक्यम्। शर्करा अक्ता उपदध्यात् इति वाक्यम्। अक्ताः नाम अञ्जनयुक्ताः इति अस्ति। अञ्जनं द्रवद्रव्येण किल कर्तव्यं, केन द्रवद्रव्येण कर्तव्यम्? अत्र द्रवद्रव्यं नोक्तं किल, जलेन वा तैलेन वा घृतेन वा इति तस्य संशयः भवति। तदर्थं मीमांसा कर्तव्या। मीमांसा शास्त्रे किम् अस्ति? संदिग्धेषु वाक्यशेषात् इति वर्तते। तदनुसारेण तेजो घृतम् इति वाक्यशेषेण निर्णयं करोति। इदानीं वाक्यार्थज्ञानं तस्य जातम्। एवं रीत्या सः सर्वत्र करोति। उदाहरणरूपेण एकं स्थलम् उक्तम्। अतः गुरुगृहे एव अवस्थाय विचारयितव्यो धर्मः। धर्मविचारं कृत्वा एव तेन बहिर्गन्तुं शक्यते। वेदाध्ययनं कृतं, साङ्गवेदाध्ययनं कृतं चेदपि गुरुगृहे तेन अवस्थाय, तत्र गुरुगृहे तेन अवस्थाय अनन्तरं गन्तव्यं भवति। तत्र पूर्वपक्षी मन्यते विनापि विधिना ज्ञान लाभान्न हि तदर्थतः कल्प्यस्तु विधि सामर्थ्यात् स्वर्गो विश्वजिदादिवत् इति। तत्र पश्यतु, अयं श्लोकः पूर्वपक्षस्य श्लोकः वर्तते। सर्वत्र ग्रन्थकारः पूर्वपक्षं श्लोकेन संगृह्णाति। अयं श्लोकः न्यायमाला श्लोकः नास्ति, पार्थसारथिमिश्राणां श्लोकः। अयं पूर्वपक्षः विनापि विधिना ज्ञानलाभात्, विधिना विनापि ज्ञानं लभ्यते। पश्यन्तु, गुरुः अध्यापयति, शिष्यः अधीते, अर्थज्ञानं सम्पादनीयम् इति विधिः नापेक्षितः। अर्थज्ञानं सम्पादनीयम् इति विधिर्नापेक्षितः। एवं किल, पुरुषस्य रागः वर्तते, आपाततः प्रतीतिर्भवति चेत् सः स्वयमेव अर्थज्ञाने प्रवर्तते। आपाततः तत्र अर्थज्ञानं भवति। आपाततः इत्यस्य संशय विपर्यय सहः निश्चयः इत्यर्थः। अप्रामाण्य ज्ञान आस्कन्दित निश्चयः इत्यपि वक्तुं शक्यते। संशय विपर्यय सहः निश्चयः भवति। बहुत्र संशयाः वर्तन्ते, बहुत्र विपर्ययाः अपि भवन्ति, भ्रमाः अपि भवन्ति। तर्हि सा किं करोति? संशयं विपर्यञ्च वारयितुं स्वयमेव प्रवर्तते। अतः अर्थज्ञानार्थं विधिः नापेक्षितः। विनापि विधिना ज्ञानलाभात् न हि तदर्थतः विधेः स्वाध्यायोध्येतव्यः इति विधेः तदर्थतः अर्थज्ञानार्थता नास्ति। तर्हि किं कर्तव्यं? वेदाध्ययनमेव विधातव्यम्, अक्षरराशिग्रहणमेव विधातव्यम्। अक्षरराशिग्रहणं विधीयते चेत् फलं किं? दृष्टं फलं किमपि नास्ति किल इति चेत्, यतः विधिः वर्तते, विधि सामर्थ्यात् स्वर्गादिफलं कल्पनीयं। विश्वजिदादिवत् इत्यस्ति। विश्वजिता यजेत इत्यत्र यथा वा स्वर्गः फलं कल्प्यते तद्वत्। मया एकस्मिन् समये उक्तं, विश्वजिन्यायस्य विषयः कः इति चेत् पिण्डपितृयज्ञः। वस्तुतः विश्वजिन्यायः इत्येव अस्माभिरुच्यते। विश्वजिता यजेत इत्यत्र स्वर्गः फलं किमपि न श्रुतं। स स्वर्गस्यात् सर्वान् प्रति अविशिष्टत्वात् इति जैमिनिसूत्रम्। सर्वेषामपि इष्टं किञ्चित् फलं वक्तव्यं, स्वर्गः इति उक्तमस्ति। तत्रापि अर्थवादेन फलं कल्पयितुं शक्यते इति मत्वा खण्डदेवाचार्यः कौस्तुभे वदति, अमावास्यायाम् अपराह्णे पिण्डपितृयज्ञैः चरन्ति इत्यस्ति। पिण्डपितृयज्ञस्य यत् फलम् अस्ति तत् किं विश्वजिन्यायेन फलं। न्यायस्तु विश्वजिन्यायः एव। तस्य उदाहरणं तावत् पिण्डपितृयज्ञः इति सः महाशयः लिखति।
स्वाध्याय संस्कार द्वारेण अध्ययनस्य अर्थज्ञान हेतुत्वं विनैव विधिना प्रमाणान्तरेण सिद्धमेवेति तादर्थ्ये विद्या विधि अनर्थक्यम्। तत्र वदति स्वाध्यायः, स्वाध्यायो नाम स्वस्य परंपरया प्राप्तः वेदभागः। कस्यचित् ऋग्वेदस्य शाकलशाखा, कस्यचित् कृष्णयजुर्वेदस्य तैत्तिरीयशाखा, कस्यचित् शुक्लयजुर्वेदस्य शाखा। एवं स्व स्व पितृपितामहादि परंपरया प्राप्तः यः वेदभागः सः स्वाध्यायः। तस्य अध्ययनं कर्तव्यम् इति शास्त्रं विधत्ते। सरे अध्ययनं कृतं तेन किं भवति? स्वाध्यायस्य संस्कारो भवति। वेदस्तावत् शब्दराशिः, अयं शब्दराशिः भवता यदि अयं शब्दराशिः भवता यदि अधीयते, अयं शब्दराशिः भवता यदि अधीयते तर्हि किं भवति? अयं शब्दराशिः संस्कृतो भवति। कथं संस्कारः? वेदराशिः द्रव्यं, वेदराशिः द्रव्यं, शब्दो द्रव्यम् एतेषां मते। शब्दो द्रव्यं यथा व्रीहिन् प्रोक्षति इत्यत्र प्रोक्षणेन व्रीहीणां संस्कारः भवति, तद्वत् वेदस्य संस्कारः भवति। अहं यदि अध्ययनं करोमि तेन अध्ययनेन वेदः संस्कृतो भवति। कथं संस्कृतः कथं भवति इति चेत् वेदः कथम् अधीयते? नियमपूर्वकं विहितकाले गुरुमुख उच्चारण अनुच्चारण रूपेण वेदाध्ययनं सम्भवति वा? भवति वा? एतादृशरीत्या वेदाध्ययनं यदि क्रियते तर्हि वेदः मत्सम्बन्धितया वर्तमानः संस्कृतो भवति। संस्कारो नाम कार्यान्तर योग्यताकरणम्। अनेन वेदेन मया यज्ञादिकम् अनुष्ठातुं शक्यते। अहं पुस्तकलिखितं पठामि, टेप् रेकार्डर् द्वारा शृणोमि, अन्यस्य मुखात् तत्र इदानीन्तनकाले लौकिकयन्त्रद्वारा वेदाध्ययनं करोमि इति मन्यताम्। सः वेदः संस्कृतः न भवति। तथा वेदाध्यायी यः भवति सः यज्ञाद्यनुष्ठाने अनर्हः। गुरुमुख उच्चारण अनुच्चारणं कर्तव्यं, नियमपूर्वकम् अनध्ययनादिकं दृष्ट्वा कर्तव्यं, स्वयं शुद्धः सन् कुर्यात्। एवं क्रियते चेत् उपयोगी भवति। अस्तु, स्वाध्यायस्य संस्कारः भवति। तर्हि स्वाध्याय संस्कृतश्चेत् सः अर्थज्ञानार्थं व्याप्रियेत। स्वाध्याय संस्कारो जातः नाम मम सविधे इदानीं स्वाध्यायः वर्तते। स्वाध्याय संस्कार शब्दस्य अन्योपि अर्थः वर्तते। मम धारणं जातं, वेदः मया धारितः इत्यपि अर्थः। अहं किं करोमि? तत्र अस्ति अग्निर्हिमस्य भेषजं भूमिरापनं महत् इत्यादि मन्त्राः सन्ति। तस्य कः अर्थः? मम स्वतः एव जिज्ञासा भवति किल। एतदर्थं विधिः नापेक्षितः, एतदर्थं विधिः नापेक्षितः। विनैव विधिना प्रमाणान्तरेण सिद्धमेव इति तादर्थे विद्यानर्थक्यम्। तदर्थं विधिः अनर्थकः, तदर्थं विधिः अनर्थकः। एवम् अर्थज्ञानार्थं विधिः न कर्तव्यः। न च अवघातादिविधिवत् नियमार्थत्वं नियमः क्रियते। तत्र नियमः किं? तत्र नियमवत् तत्र व्रीहीन् अवहन्ति इत्यस्ति। व्रीहीन् अवहन्ति इति वाक्यम् अनावश्यकं वस्तुतः। यतः तण्डुलान् पिनष्टि पुरोडाशं श्रपयति। पुरोडाश कर्तव्यश्चेत् व्रीहीणाम् अवघातं विना न भवति, न भवति किल। तर्हि अवघातः किमर्थं विहितः? भो, अवघातः स्वतः एव प्राप्तः, परन्तु सः कदाचित्
तत्र नखविदलनादिना प्रवर्तेत तदानीम् अवघातः नियम्यते, अवघातः कर्तव्यः नियमः क्रियते। तद्वत् तद्वत् अत्रापि नियमः क्रियते। अर्थज्ञानम् अयम् इच्छति, अर्थज्ञानं बहु प्रकारैः भवति। नियमपूर्वकं वेदाध्ययनेन अर्थज्ञानं भवति, अथवा तत्र मया इदानीम् आधुनिकयन्त्रादिविषये उक्तमस्ति पुस्तकपाठादिना। तत्र तु प्राचीनकाले आधुनिकयन्त्राणि नासन् इति कृत्वा तैः एवं लिख्यते, पुस्तकनिरीक्षणादिना इति लिख्यते। अनन्तरं छन्नेनाथ छलेन वा इति अस्ति धर्मशास्त्रं। गुरोः सविधे गत्वा प्रष्टुं मनः नास्ति इति मन्यताम्। तर्हि किं करोति? तत्र पार्श्वगृहे वर्तते, यदा यदा सः पाठयति तदानीं पार्श्वगृहे उपविशति, स्वयम् अनुसन्धानं करोति। इदं सर्वथा प्रामाणिकं। यथा तस्य अयं गुरुः इति वचने क्लेशः अस्ति। अनन्तरं केचन एवं कुर्युः, तस्य सविधे प्रष्टुं मनः न भवति। किं कुर्वन्ति? तत्र गत्वा अस्याः पङ्क्ते अर्थः उच्यतां पश्यामि इति उच्यते। यदा परीक्षारीत्या पृष्ट्वा अर्थं गृह्णन्ति। इदं सर्वं धर्मशास्त्रे विरुद्धं वर्तते। अतः यदि सः प्रकारान्तरेण अर्थज्ञानार्थं प्रयतेत तदानीम् अप्राप्तांशपूर्णम्। अप्राप्तांशः नियमवद् अध्ययनं तत् पूर्णं क्रियते। नियमवद् अध्ययनेनैव कर्तव्यम्। अर्थज्ञान तत्र नियमः अप्राप्तांशपूर्णम् इति वदन्ति। नाम तत्र यथावत् गुरुमुख उच्चारणेन अर्थज्ञानं तु सम्भवति। सः एकः प्रकारः अस्त्येव, अन्येपि प्रकाराः सन्ति। स्वयमेव अयम् अस्मिन् प्रकारे आगच्छति चिन्ता नास्ति। यदि सः अन्यस्मिन् प्रकारे गन्तुं कामः तदानीं शास्त्रं नियमयति, न इदमेव कर्तव्यम् इति। अवघातो हि दर्शपूर्णमास अपूर्वे नियम्यते। पूर्वपक्षी वदति अवघातः पूर्वस्यां दिशि उपविश्य अध्ययनं कर्तव्यम् एवं तत्र अवघात नियमः उच्यते किल। अवघात नियमे कश्चन विशेषः वर्तते। कः विशेषः चेत् अवघातः भवता न क्रियते। अन्येन प्रकारेण यदि भवान् तत्र तण्डुलान् सम्पादयति, तुषविमोकं सम्पादयति, तर्हि दर्शपूर्णमास अपूर्वं न भवति। दर्शपूर्णमासौ इति इष्टेः नाम का इष्टिः, प्रकृति इष्टिः, मुख्य इष्टिः। तस्याम् इष्टौ आग्नेयः इति एकः यागः, षड् यागाः। तत्र आग्नेयः इति एकः यागः, अग्निशोमियः इत्यपि अस्ति। आग्नेययागे पुरोडाशः द्रव्यम्। पुरोडाशस्तावत् तण्डुलान् विना न भवति, तण्डुलाश्च तुषविमोकं विना न भवन्ति, तुषविमोकश्च अवघातेन विना न भवति। अवघातः प्राप्तः, तथापि व्रीहिः न वहन्ति इति वाक्यम् अवघातं नियमयति। तस्य नियमस्य किं फलम् इति चेत् दर्शपूर्णमास अपूर्वं फलम्। अन्यथा किं भवति? दर्शपूर्णमास अपूर्वं न भवति। भवान् गृहे सिद्धं तण्डुलं स्वीकृत्य तत्र गच्छति चेत् तत्र दर्शपूर्णमास अपूर्वं न भवति, कर्म व्यर्थं भवति। कर्मणः फलम् अपूर्वं किल। कर्म क्रियते अपूर्वं न भवति चेत् इति। तत्र दर्शपूर्णमास अपूर्वे नियम्यते। अवघात निष्पन्नैरेव तण्डुलैः अपूर्वं सिद्ध्यति इति न तण्डुलस्वरूपे। तण्डुलस्वरूपे नियमः नास्ति। तण्डुलस्वरूपे नियमः अस्ति चेत् तण्डुलः कथमपि सम्पादयितुं शक्यते। तण्डुलस्वरूपे अवघात नियमः इति उच्यताम्। तर्हि किं भवति? तण्डुलः सम्पादनीयः किल, आपणात् आनीय कर्तुं शक्यन्ते। आपणात् तण्डुलस्वरूपः सम्पादनीयः। तण्डुलस्वरूपम् अवघातेन सम्पादनीयम् इति उच्यते। तण्डुलस्वरूपं सम्पादनीयम् इत्यस्ति। श्रूयतां। तण्डुलस्वरूपं तावत् मया अन्येन प्रकारेणापि सम्पाद्यते। का अनुपत्तिः?
कापि अनुपत्तिर्नास्ति दण्डस्वरूपं तु जातमेव किल नियमः नखवेदनादिना तण्डुलस्वरूपं नैव सम्पादनीयम् अपि तु अपघातेनैव तर्हि स्वरूपे एव नियमः सञ्जातः स्वरूपे तथा नास्ति तत्र तण्डुलस्वरूपम् अवघातेनैव सम्पादनीयम् इति भवति किल तथा नियमः नास्ति तथा उच्यते चेत् तण्डुलस्वरूपे नियमः पर्यवसन्नः तथा नियमः नास्ति नियमः दर्शपूर्णमास अपूर्व साधनीभूत तण्डुलान् अवघातेनैव सम्पादयेत् तर्हि एते तण्डुलाः यद्यपि अन्य प्रकारेण निष्पाद्येन न परन्तु दर्शपूर्णमास अपूर्व साधनत्व न भवति तत्र दर्शपूर्णमास अपूर्वम् एव तत्र नियामकं वर्तते एवं किल तण्डुलस्वरूपे नियमश्चेत् तण्डुलस्वरूपं कथमपि सम्पाद्यते इति तत्र वदति प्रमाणान्तरविरोधात् तत्र प्रमाणान्तरविरोधः भवति तण्डुलस्वरूपे अत्र पश्यन्तु पङ्क्तिं पश्यन्तु अवघातनिष्पन्नैरेव तण्डुलैः अपूर्वं सिद्ध्यति तर्हि दर्शपूर्णमास अपूर्व साधनीभूत तण्डुलान् अवघातेन सम्पादयेत् इत्यर्थः ज्ञातं वा तण्डुलस्वरूपम् अवघातेनैव सम्पादयेत् इत्युक्तौ सा पृच्छति किमर्थं मया अवघातेनैव तण्डुलस्वरूपं सम्पादनीयं तण्डुलास्तमो लभ्यन्ते किल लौकिकप्रयोजनम् उद्दिश्य शास्त्रं किञ्चित् विदधाति चेत् अयं प्रश्नः सर्वदा भवति तद् लौकिकं तु लभ्यते एव इति प्रमाणान्तरविरोधात् तत्र प्रमाणान्तरम् इदमेव प्रत्यक्षादि प्रमाणविरोधः तण्डुलः अवघातेनैव सम्पादयति इत्युक्तौ प्रत्यक्षविरोधः सः प्रत्यक्षविरोधः अवघातेनैव तण्डुलं सम्पादयेत् इत्युक्तौ शास्त्रं विरुद्धं भवति अवघातेनैव तण्डुलं सम्पादयेत् इत्युक्तौ तण्डुलः अन्येन प्रकारेण सम्पादयितुं न शक्यते वा तर्हि किमर्थं तथा वदति शास्त्रं न तण्डुलः अन्येन प्रकारेण सम्पादयितुं शक्यते दर्शपूर्णमास अपूर्व साधनीभूत तण्डुलः न सम्पादयितुं शक्यन्ते तद्वदिहापि ज्ञानस्य अध्ययनमन्तरेणापि दर्शनात् ज्ञानं तु अध्ययनमन्तरेणापि दृश्यते बहवः वेदाध्ययनं न कुर्वन्ति परन्तु वेदार्थज्ञानं प्राप्तवन्तः केचन दृश्यन्ते इदानीं तत्र एकः कर्णाटकदेशे एकघण्टापर्यन्तम् अग्निमेळे पुरोहितम् इति वाक्यस्य अर्थं वर्णितवान् मया प्रायः 28 वत्सरेभ्यः प्राक् इदं श्रुतम् अनन्तरं कश्चन पृष्टवान् तं मन्त्रं भवान् वदतु इत्युक्तौ सा मन्त्रः मया वक्तुं न शक्यते इत्युक्तौ अहं न शिक्षितः मन्त्रं वक्तुं न शक्नोमि इत्युक्तवान् यतः ज्ञानस्य अध्ययनमन्तरेणापि दर्शनात् तत्स्वरूपे नियमः सम्भवात् तत्स्वरूपे नियमः सम्भवात् ज्ञानस्वरूपे नियमः कर्तुं न शक्यते ज्ञानम् अर्थज्ञानं तु अन्येनापि प्रकारेण भवति अध्ययनेनैव ज्ञानं सम्पादयति इत्युक्ते किं ज्ञानम् अन्यथा भवति किल अध्ययनेनैव इति कथं वाक्यं विरुद्धं भवति इति अतः कृत्वपूर्वेष्वेव अध्ययननियमः विधातव्यः अतः किं कर्तव्यं कृत्वपूर्वेषु नियमः नाम अध्ययनं कुर्यात् किमर्थं कुर्यात् तत्र किमर्थं कुर्यात् अर्थज्ञानार्थं कुर्यात् अरे अर्थज्ञानं तावत् अन्यथापि भवति किल न अध्ययनेन अर्थज्ञानं सम्पाद्य यदि भवान् कृत्वनुष्ठानं करोति तदानीमेव क्रतवः सार्थकाः भवन्ति साद्गुण्यवन्तः भवन्ति इति वक्तव्यम् तदेव लिखति आचार्यः अधीतैरेव वेदैरवगतानि कर्माणि फलदानि अध्ययन विशिष्टैरेव वेदैः अवगतानि कर्माणि अवगत अर्थज्ञान विषये वदति
वेदाध्ययनं कृत्वा अर्थज्ञानं सम्पाद्य कर्मानुष्ठानं क्रियते चेदेव फलं भवति इति वक्तव्यं। न चैवं युक्तम्, इदम् अयुक्तम्। इदं पूर्वपक्षी वदति एवं त्वया वक्तव्यम्, अर्थज्ञानपर्यन्तत्ववादिना वक्तव्यम्, इदम् अयुक्तं। कुतः? अकृत्वर्थत्वादध्ययनस्य अध्ययनं कृत्यर्थं वा? अध्ययनं स्वाध्यायोऽध्येतव्यः इति उक्तम्, अध्ययनं कृत्यर्थं वा? न कृत्यर्थम्। कुतः? अनारभ्याधीतत्वात्। अनारभ्याधीतम् इति पदमस्ति। अनारभ्याधीतं नाम कस्मिंश्चित् क्रतुप्रकरणे पठितं चेत् तद् आरभ्याधीतम्। इदानीं दर्शपूर्णमासक्रतुप्रकरणम् अस्ति, तत्र एकं वाक्यं पठितम् इति मन्यताम्। इदं वाक्यम् आरभ्याधीतं, तत् प्रकरणे पठितं वाक्यम्। इदं वाक्यं तत् प्रकरणे पठितस्य क्रतोः विषये एव भवति किल? अनारभ्याधीतानि वाक्यानि बहूनि वर्तन्ते। तत्र तस्य वाक्यस्य तु सर्वत्र गमनं, कोऽपि निर्बन्धः नास्ति। आरभ्य पदार्थः कः? प्रकरणम् आरभ्य किञ्चित् क्रतुप्रकरणम् आरभ्य अधीतं। पश्यन्तु, उदाहरणं वदामि। बहूनि वाक्यानि सन्ति। पश्यन्तु, वायुर्यज्ञश्चेतमालभेदभूतिकामः। अनन्तरं किमस्ति? वायुर्वेक्षेपिष्ठा देवता इत्यस्ति किल? वायुर्वेक्षेपिष्ठा देवता इति अनारभ्याधीतवाक्यं नास्ति, तस्मिन् क्रतुप्रकरणे पठितं वाक्यम्। अनारभ्याधीतवाक्यं प्रसिद्धं वदामि वा? यस्य पर्णमयी जुहुर्भवति न पापग्श्लोकं शृणोति इति वाक्यमस्ति। यस्य पर्णमयी, पर्ण नाम पलाशवृक्ष, पर्णमयी जुहुः जुहुर्बभूर्ध्रुवा इति शुचः नाम, जुह्वा जुहोति। पर्णवृक्षविकारः जुहुर्भवति इति वाक्यमस्ति। अनारभ्याधीतवाक्यं कस्मिंश्चित् प्रकरणे नास्ति। अस्तु, प्रकृतं पश्यामः। अनारभ्याधीतम् इदं वाक्यम्, अतः कृत्वर्थमिति वक्तुं न शक्यते। क्रतुप्रकरणे इदं वाक्यं पठितं चेत्, क्रतुप्रकरणे इदं वाक्यं पठितं चेत् अस्माभिः एवं वक्तुं शक्यते, ओहो क्रतुप्रकरणे इदं वाक्यं पठितम्, अतः कृत्वर्थम् इदं। वेदाध्ययनेन अर्थज्ञानं, वेदाध्ययनेनैव अर्थज्ञानं सम्पाद्यते चेत् क्रतुः सफलः भवति इति वक्तुं शक्यते। क्रतुप्रकरणे इदं वाक्यं न पठितं। यद् अनारभ्याधीतम् अस्ति तत् सर्वत्र प्रसरति इत्युक्तं खलु? सत्यं। तेन कृत्वर्थत्वमपि सम्पादयितुं शक्यते। समीचीनं। तत्र अनारभ्याधीतं वाक्यं सर्वत्र भवति। अनारभ्याधीतं सर्वत्र भवति, तर्हि सर्वत्र भवतु। तदेव किल, यः हेतुः भवता उक्तः स एव हेतुः अस्माकं पक्षे भवति किल इति चेत् श्रुत्याद्यभावाच्च अक्रत्वर्थत्वम्। अनारभ्याधीतं तु सर्वत्र गच्छेत्, परन्तु विनियोजकं प्रमाणम् अपेक्षितं। यस्य पर्णमयी जुहुर्भवति इत्यत्र वाक्यप्रमाणम्। श्रुतिः लिङ्गं वाक्यं प्रकरणं स्थानं समाख्या इति विनियोजकप्रमाणानि। तत्र एकमपि प्रमाणमत्र नास्ति। कस्य विषये? स्वाध्यायोऽध्येतव्यः इति वाक्यस्य विषये किमपि प्रमाणं नास्ति। इदं वाक्यं कृत्वर्थम् इति कथं वक्तुं शक्यते इति। तस्मात् अदृष्टार्थमेव स्वाध्यायाध्ययनं। तर्हि स्वाध्यायाध्ययनं किमर्थम्? अदृष्टार्थम् इति अध्ययनमात्रादेव समाप्ते शास्त्रार्थे। वेदाध्ययनं कृतं, शास्त्रार्थः समाप्तः, अधीत्य स्नायात्। अधीत्य स्नायात् इति स्मृतिवाक्यं, परन्तु स्मृतिरपि विधिरेव। स्मृत्या तत्र स्मृत्या उन्नीता श्रुतिः प्रमाणं भवति। समाप्ते शास्त्रार्थे गुरुगृहात् समावर्तितव्यः। गुरुगृहात् समावर्तितव्यः, शास्त्रार्थः समाप्तः, तर्हि गुरुगृहात् समावर्तनं कर्तव्यम्। अवगतं वा इति पूर्वपक्षः। तत्र अभिधीयते
लभ्यमाने फले दृष्टे नादृष्ट परिकल्पना विधेयस्तु नियमार्थत्वात् नानर्थक्यं भविष्यति इति। लभ्यमाने फले दृष्टे इति वर्तते। तत्र फलं तावत् दृष्टं किंचित् लभ्यते, न हि दृष्टे अनुपपन्नं नाम इति वाक्यमस्ति। दृष्टे सति नादृष्टकल्पना इति। दृष्टे संभवति दृष्टफलकत्वे अदृष्टफलकल्पनायाः न्यायः एवं तदेव अत्र श्लोकरूपेण उच्यते। लभ्यमाने फले दृष्टे न अदृष्टपरिकल्पना। तर्हि अर्थज्ञानार्थत्वं लोकतः सिद्धमेव किल। तर्हि किमर्थम् अर्थज्ञानार्थत्वम् अत्र विधीयते इति चेत् विधेश्च नियमार्थत्वात् अयं विधिः नियमार्थः भवति। अध्ययनेनैव अर्थज्ञानं सम्पादयेत् इति। अतः अनर्थक्यं नास्ति। तर्हि पूर्वपक्षे उक्तवान् अत्र नियमः वक्तुं न शक्यते इति किल। तत् समाधानं वक्ष्यते। अत्र एतावदस्तु।